व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशात्। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। साम्प्रतं हलन्त्यम् इति सूत्रस्य व्याख्यानं प्रचलति। तत्र हलन्त्यम् इति सूत्रस्य उच्चारणे सति अत्र वाक्यार्थबोधस्य समस्या भवति। यथा पूर्वदिने उक्तमासीत् यद् वाक्यार्थज्ञाने पदार्थज्ञानं कारणम् इत्यस्य नियमस्य सत्त्वात् अत्र हलन्त्यम् इति सूत्रे अन्त्यपदस्य ज्ञानं वर्तते। यस्मात् पूर्वमस्ति परं नास्ति असौ अन्त्यः, किन्तु हलपदस्य ज्ञानं नास्ति इति कृत्वा अत्र वाक्यार्थबोधः न स्यात्। हलितपदार्थस्य ज्ञानम् आदिरन्त्येन सहेता इति सूत्रेण भवति। तत्र च इत्पदं वर्तते यस्य ज्ञानं नास्ति। आदिपदस्यापि ज्ञानं वर्तते यस्मात् पूर्वं नास्ति परमस्ति असौ आदिः। अन्त्यपदस्यापि ज्ञानं वर्तते सः इति पदस्यापि ज्ञानं वर्तते, किन्तु इत्पदस्य ज्ञानं नास्ति। इत्पदस्य ज्ञानं तदैव स्यात् यदा हलन्त्यम् इति सूत्रेण इति संज्ञा स्यात्। तत्र हल इति पदं वर्तते। यदा हल पदार्थस्य ज्ञानं स्यात् तदा हलन्त्यम् सूत्रस्य वाक्यार्थबोधः स्यात्। तदनन्तरम् इत्पदार्थस्य ज्ञानं स्यात्। यदा इत्पदार्थस्य ज्ञानं स्यात् तदा आदिरन्त्येन सहेता इति सूत्रस्य वाक्यार्थबोधः स्यात्। तेन हलपदार्थज्ञानं स्यात्। एवं रीत्या अत्र अन्योन्याश्रयदोषः आपतति। तस्य निवारणाय तत्र कात्यायनेन वार्तिकं लिखितं सिद्धं तु लकारनिर्देशात् इति। एतस्य व्याख्यानं पूर्वदिने सञ्जातमासीत्। अत्र एतस्य वार्तिकस्य व्याख्यानं विदधाति भाष्यकारः। सिद्धमेतत् कथं लकारनिर्देशः कर्तव्यः। हलन्त्यम् इति संज्ञं भवति लकारश्च। अत्र भाष्यस्य अयम् आशयः यत् अत्र लकारस्य लकारस्य पृथक्तया निर्देशः करणीयः। तेन लकारस्य पृथक्तया निर्देशः स्यात्। तस्य अर्थः यद्यपि भाष्यकारेण कथितः हलन्त्यम् इति संज्ञं भवति लकारश्च इति भवति। लकारश्च इत्युक्तं चकारेण तत्र अनुक्तस्य समुच्चयात् अत्र लकारश्च इति संज्ञं भवति इति तत्र स्वरूपं स्यात्। किन्तु एतस्मिन् विषये किमपि भाष्यकारेण नोक्तम्। यदा लकारः अपि तत्र पठितः स्यात् तर्हि तत्र हल्लोरन्त्यम् इति वा स्यात्। अत्र हल् चल्ला च इति अत्र अथवा तत्र सूत्रद्वयं स्यात्। हलन्त्यम् इति लकारश्च इति। एतस्मिन् विषये मतद्वयम्। कैयटः एतस्य व्याख्यानं विदधाति यत् हल् छल्ल च अनयोः समाहारः हल्ल इति भवति। लकारस्य संयोगान्तस्य लोपः इति सूत्रेण लोपे सति अत्र हलन्त्यम् इति सूत्रं निष्पद्यते। यः शिष्यते सलुपमानार्थाभिधायी इति नियमस्य जागरूकत्वात् तत्र लकारः इति भवति। हल् च अन्त्यं हल् च इति भवति। एवं रूपेण अर्थः एतस्य सूत्रस्य निष्पद्यते।
अतएव कैयटः कथयति पूर्वं लकारस्य संज्ञा विधेया तेन हल इति प्रत्याहारः उत्पद्यते तत्र हल च ल च इति समाहारः द्वन्द्वं कृत्वा संयोगान्तस्य लोपः इति लकारो लुप्यते। एतस्य विषयस्य नागेशभट्टः तत्र निराकरणं करोति। सः कथयति यद्यपि पूर्वं तत्र व्याख्यानं विदधाति अलन्त्यम् इत्युत्तरं लश्चैति वाक्यान्तरकरणात् तदर्थबोध्यात् पूर्वं कथं तस्य बोधः इति पूर्वं लकारस्य संज्ञा एवं रूपेण तत्र व्याख्यातवान्। अत्र पाठक्रमात् अर्थक्रमो बलीयान् इति मत्वा पूर्वं लकारस्य संज्ञा अनन्तरं हल इति प्रत्याहारः एवं रूपेण यत् कैयटस्य व्याख्यानं तस्यैव अनुमोदनं करोति। अनन्तरं समाहारद्वन्द्व इति विषये कथयति एवञ्च भाष्ये कर्तव्यपदं व्याख्येयपरमिति भावः तथा व्याख्या करणीया कर्तव्यं नाम तथा व्याख्या करणीया। वस्तुतस्तु भाष्ये कर्तव्यपदं यथाश्रुतमेव कथयति तत् कर्तव्यार्थात् पृथक्तया तत् वाक्यमेव करणीयमित्यर्थः। किमर्थं कैयटस्तु चिन्त्यः कैयट कथनं चिन्त्यं वर्तते कथं चिन्त्यं वर्तते यणः प्रतिषेधारम्भेण झलापकर्षेण च संयोगान्त लोपात् प्राप्ते परन्तु यणः प्रसिद्धो वाच्य इति वार्तिकेन तस्य निषेधः स्यात् यतो लकार यण वर्तते तस्य प्रसिद्धः भविष्यति। एकं समाधानं। द्वितीयं समाधानं तत्र झलग्रहणम् अपकृष्य तत्र हलन्त्यम् इति सूत्रे चेत अर्थः क्रियते संयोगान्तस्य लोपः इति सूत्रे हलग्रहणस्य अपकर्षणं विधाय अत्र संयोगान्तस्य झलः लोपः स्यात् इत्यर्थः क्रियते तदापि तत्र झलप्रत्याहारे लकारस्य अभावात् तत्र लोपः न स्यात् इत्येवं रूपेण समाहितम्। फलतः अत्र तादृशं पृथक् वाक्यमेव करणीयम् इत्येव भाष्यकारस्य आशयः न तु अन्यः आशयः। तत्र कारणम् इत्थमपि वर्तते अत्र समाहारद्वन्द्वोऽपि न भवितुमर्हति। समाहारद्वन्द्वः कुत्र भवति सह विवक्षायाम्। अत्र लकारस्य ज्ञानं तु वर्तते हल पदार्थस्य ज्ञानं नास्ति अतः सह विवक्षा एव न भवितुमर्हति। तो सह विवक्षायाः अभावात् अत्र समाहारद्वन्द्वोऽपि न भवितुमर्हति। अपि च वक्तॄणां सह बोधः सम्भवेन अर्थात् यथा वक्ता उच्चारयति तथैव श्रोतॄणामपि तथा बोधः भवतु सह तत्र वक्तॄणां सह बोधः सन्नाझरो इति सूत्रवाक्यापारसमाप्तिन्यायेन भाविसंज्ञया पूर्वाचाराणाम् अव्यवहारेण चेदुच्यते भाविसंज्ञाम् आदाय तस्य अर्थबोधः भवति इति कृत्वा अत्र अर्थबोधस्य कथञ्चित् सत्त्वात् सविवक्षा भवितुमर्हति। सविवक्षायाः सत्त्वात् अत्र समाहारद्वन्द्वः अनन्तरं तादृशं कार्यं भवति इति भाष्यकारस्य आशयं वक्ति नागेशभट्टः। अतः द्वन्द्वः अत्र न भवितुमर्हति। अतः भाष्ये निर्देशः कर्तव्यः इति उक्तं निर्देशानाम् उच्चारणं तादृशं पृथक्तया उच्चारणं करणीयं न तु अत्र लुप्तनिर्देशः करणीयः। अर्थात् हलन्त्यम् इत्येव वाक्यमस्तु लकारस्य इति अपरं वाक्यम् अस्तु एवं नास्ति हलन्त्यम् इत्येव वस्तु तेनैव हलन्त्यम् सूत्रेणैव तादृशः अर्थबोधः करणीयः इति भाष्यकारस्य आशयः नास्ति इति भाष्यकारः वदति। अत्र सूत्रत्वादपि लोपः न कर्तुं शक्यते। कस्यचित् एतत् अयमपि आशयः वर्तते यत् हलन्त्यं ल इति प्रश्लेषः सौत्रस्य तस्य लोपः इति लोपः भवति इति कस्यचित् कथनं यद् वर्तते तदपि शोभनं नास्ति। अत्र एवं भूता व्याख्यानस्य ऐस्राण तत्र गौरवः। अतः
तत्र भाष्यकार्य रीत्या एव समाधानं करणीयं। भाष्यकारस्य अयमेव आशयः यत् हलन्त्यम् इति सूत्रम् अस्तु, अनन्तरं लकारश्च इत्यपि भवति। एवं रूपेण तत्र आशयः वदति। अत्र टिप्पणीकारः दातिमथः कथयति यत् यथा स्वरूपं वर्तते तथैव व्याख्यानं करणीयम्। उपक्रमोपसंहाराभ्याम् अत्र युकोणचि सूत्र विहित आदेश विषयत्वस्य तेषाम् आरम्भः प्रत्याख्यानयोः फलैक्याय संयोगान्तलोपापेक्षया बहिरंगत्वयोग्यत्वस्यैव यणः प्रतिषेधस्य अङ्गीकरणीयत्वेन। यस्य बहिरंगस्य प्रतिषेधः भवति तादृशस्यैव अत्र लोपः भवति। प्रकृतः लकारः बहिरन्तयोग्यत्वं नास्ति, अतः तत्र प्रतिषेधः न भविष्यति। एवं झल रूपदस्यापि अनुवृत्तिः बहिरंगतया सिद्धलोपाभावसाधिका एवं रूपेण स्वीक्रियते। फलतः अत्र दोषः नास्ति। अत्र द्वन्द्वस्य विषये या स्थितिः वर्तते सापि तत्र भवितुमर्हति। भवतु नाम अत्र सविवक्षाभावेपि क्वचित् तत्र समासः भवति, द्वन्द्वः भवति। अत्रापि सौत्रत्वात् सविवक्षामाश्रित्य अत्र द्वन्द्वः क्रियते। बहिरंगतया सिद्धत्वयोग्यत्वमादाय यणः प्रतिषेधो वा चेत् लोपस्य अप्रवृत्तेः तत्र लकारस्य इति संज्ञायां सत्यां तस्य लोपयति, लोपे गच्छति, हलन्त्यमिति स्वरूपं सिद्ध्यति इति दीधि तत्र दाधिमथस्य एतस्य शिवदत्तशर्मणः तत्र आशयः एवं रूपेण टिप्पण्यां सः कृतवान्। अनन्तरम् एकशेषनिर्देशात्वा इति भाष्यकारः प्रस्तौति। सः कथयति अथवा एकशेषनिर्देशोऽयम् हल च इति हल, हलोः अन्त्यं हलन्त्यम्, हलन्त्यम् इति संज्ञा भवति। अर्थात् हल हलन्त्यम्, अर्थात् उपदेशे इत्यस्य अनुवृत्तिर्भवति, इत्यस्य अनुवृत्तिर्भवति। पूर्वसूत्रात् उपदेशे यः हल तस्य इति भवति। हल इति यः प्रत्याहार घट अन्त्यं च यत् हल तत् इति संज्ञा भवति। एवं रूपेण तत्र क्रियते। एतस्यापि विषये कैयटेन प्रतिपादितं हस्य ल हल इति एवं षष्ठी समासः इति पदे भवति। हल इत्येकः षष्ठी तत्पुरुषः, द्वितीयः प्रत्याहारः। अनयोः अत्र एकशेषः भवति। नपुंसक नपुंसकमे नैके वच्चासन्यतरस्याम् इति सूत्रेण अत्र एकशेषः क्रियते। तत्र नपुंसकम् अनुपुंसके नैकवचनासन्यतरस्याम् इति नियमस्य प्रवृत्तिः कथं स्यात् इति प्रश्नः जायते। तत्र समादधाति कैयटः तत्र एकं हल पदं पुल्लिङ्गं भवति, अपरं च नपुंसकम्। फलतः अत्र नपुंसकम् अनुपुंसके नैकवचनासन्यतरस्याम् इति सूत्रस्य प्रवृत्तिः भवितुमर्हति। अत्र एकवद्भावः भवति। एकवद्भावस्य सत्त्वात् हलः अन्त्यं हलन्त्यम् इत्येव रूपं सिद्ध्यति। अतः न कश्चन दोषः। एतस्मिन् विषयेऽपि तत्र नागेशभट्टः कथयति यत् अत्र सम्बन्धसामान्यषष्ठ्या समासे पर्यवसानगत्या सामीप्यलाभः। यद्यपि सामीप्यं षष्ठ्यर्थः नास्ति, तथा परंतु संबंध सामान्यमादाय तत्र षष्ठी समासः क्रियते। परिवसानगत्य अत्र तत्र सामीप्यस्य लाभः भवति, अर्थात् सामीप्ये तत्र अवयवत्वारोपात् एवं तत्र समासाविभावत्वेन समासः भवितुमर्हति। एवं तस्य आशयः मन्ये। अत्र यह तत्र इतरस्य इति कथनं वर्तते। अत्र एकस्पुलिङ्गतात् इतरस्य नपुंसकत्वात्
एवं रूपेण यत् कथनं वर्तते नागेश तत्र कैयटस्य तस्मिन् विषये नागेशः कथयति प्रकृते अन्त्यपद असामानाधिकरण्यात् इति वा अन्त्यपद सामानाधिकरण्यात् अत्र अन्त्यपद सामानाधिकरण्यात् एवं रूपेण तथा तस्य नपुंसकत्वं भवति अर्थात् प्रथमं हल्पदं पुल्लिङ्गं द्वितीयं च हलपदं तत्र नपुंसकं कथा नपुंसकं भवति अन्त्यम इति नपुंसकस्य विशेषणस्य तत्र सत्त्वात् इति तात्पर्यं तस्य भवति एवं किन्तु नागेशः कथयति वस्तुतः इदं चिन्त्यम् एवं अर्थश्रेष्ठत्वे तत्पुरुषेऽन्त्यपदासम्भवेन हलित संज्ञं भवति हलन्त्यं चेत् संज्ञं भवति इति वदेत् अर्थात् यदि भाष्यकारस्य इत्थम् इष्टः स्यात् यत् अत्र तादृशः तत्पुरुष समासः वर्तते तर्हि हलित संज्ञं भवति हलन्त्यं चेत् संज्ञं भवति इति कथनं स्यात् भाष्यकारस्य किन्तु भाष्यकारस्य कथनं किं वर्तते हल च हल हल हलन्त्यम इति संज्ञं भवति एवं रूपेण कथनं वर्तते अनेन प्रतीयते अत्र वाक्यद्वयमपि अन्त्यपदघटितं हलः अन्त्यम् इति भवति अन्त्यं हल इति भवति एवं रूपेण तत्र स्वरूपम् एतस्य भवति कथं यतो हि यत् हल च अहल च इति हलौ हलोः अन्त्यं हलन्ति इति अत्र एकशेषे सति स्वरूपं भवति द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकमपि सम्बध्यते इति रीत्या अत्र अन्त्यपदस्य प्रथम हलपदेपि सम्बन्धो भवति द्वितीय हलपदोपि भवति तेन अन्त्यं हल इति भवति हलः अन्त्यम् इति भवति एवं रूपेण तत्र स्वरूपं जायते तयोश्च तथैव उच्चारणं भाष्ये हल सूत्रान्त्यम् अन्त्यं च हल इति भाष्यार्थः इति वदति अत्र एकशेषपदेन अत्र भाष्ये तन्त्रं लक्ष्यते अन्यथा सव्यक्षाभावात् एकशेषः शास्त्रीयः न स्यात् इति तात्पर्यं वदति नागेशभट्टः अत्र किञ्चित् चिन्तनीयं विद्यते भाष्यकारः यादृशं सिद्धान्तकौमुद्यां प्रतिपादितं यत् तत्र अन्वयाश्रय दोष परिहाराय हलन्त्यं सूत्रस्य आवृत्तिः क्रियते तादृशं स्वरूपं महाभाष्ये कुत्रापि नागतम् अत्र एतदेव समाहितम् एकशेष निर्देशात् वा इत्येव स्वरूपं वर्तते तत्र नागेशभट्टः एतस्य स्वरूपं कथितवान् यत् हल सूत्रान्त्यम् अन्त्यं च हल इति भाष्यार्थ एवं रूपेण ब्रवीति कैयटश्च तथैव हल हल इत्यत्र समाहारमत्व वाक्यं वदति एवमेव द्वितीय व्याख्यानकर्ता अस्य ग्रन्थस्य यः वर्तते तत्र काशिकाकारः सोऽपि तथैव कथयति उपदेशे इति वर्तते अन्ते भवन्त्यं धात्वादे समुदायस्य यत् अन्त्यं हल तत् संज्ञं भवति अविनित्रिणकारः लिप्तिककारः एवं अयुचितिचकारः उपदेशे इत्येव अग्निचित् सोमसुत हस्य ल हल इति द्वितीयम् अत्र हल ग्रहणं तत्रोपात्तं द्रष्टव्यं तेन प्रत्याहार पाठे हल इति लकारस्य इति संज्ञां गृहे तथा सति हलन्त्यमित्यत्र प्रत्याहारे न इति रेत्राश्रय दोषो भवति एवं रूपेण अत्र विचार्यते अत्र हस्य ल हल इति द्वितीयं हल ग्रहणं तन्त्रेण उपात्तं द्रष्टव्यम् इत्येवं रूपेण ब्रवीति तस्यैव ग्रहणम् अत्र नागेशभट्टेन कृतम् अत्र वर्तते यत् तन्त्रेण तत्र उच्चारणं भवति
फलतः तंत्रेण तस्य उच्चारणस्य संभवात् अत्र दोषः न भवति। अत्र विचारः भवति किम एकशेषेण उच्चारणमत्र तंत्रेण वा उच्चारणम्। भाष्यकारः एकशेषात् वा इति ब्रवीति। अन्ये व्याख्याकारः तस्य तंत्रम् इति स्वरूपं मत्वा तथा व्याख्यानं विदधति। तत्र किं करणीयमस्ति? तत्र कारणमस्ति चेत् अत्र एकशेषः स्वीक्रियते तर्हि स विवक्षायाः अभावात् अत्र तथा न भवितुमर्हति। फलतः अत्र किं करणीयम्? अत्र स्वरूपद्वयमेव अवशिष्यते। तन्त्रमस्तु आहुषित सूत्रस्य आवृत्तिरस्तु। भट्टोजीदीक्षितः प्रभृतयः अत्र आवृत्तिं स्वीकृत्य कार्यं कृतवन्तः सन्ति। प्रक्रियाकौमुद्यामपि तत्र हलन्त्यम् इति सूत्रस्य तत्र आवृत्तिः नैव स्वीकृता वर्तते। तत्रापि एकमेव हलन्त्यं दत्तं वर्तते। सिद्धान्तकौमुद्यामेव केवलं तादृशं स्वरूपम् आयाति। तेन ज्ञायते अत्र एकशेष इति पदस्य यद्यपि स्वरूपं न भवितुमर्हति तथापि तंत्रेण तथा साधयितुं शक्यते इति कृत्वा अत्र नागेशेन अत्र एकशेष शब्देन च भाष्ये तंत्रं लक्ष्यते इत्युक्तवान्। एवमेव तत्र काशिकाकारोऽपि तंत्रेण इति व्यवहारं कृतवान्। किन्तु भट्टोजीदीक्षितः तंत्रमपि न मन्यते। स स्वीकरोति हलन्त्यं सूत्रस्य आवृत्तिरेव लघीयसी। यद्यपि अत्र अनेके विचाराः समागताः प्रौढमनोरमायां नागेशभट्ट रचित लघुशब्देन्दुशेखरे च येषां चर्चा अग्रे अयं जनः करिष्यति। साम्प्रतं विचारणीयं किं करणीयम् अत्र। वस्तुतः अत्र तंत्रेणापि उच्चारणं क्रियते चेत् तर्हि तंत्र विषये सह विवक्षायाः स्थितिर्भवतु न वा भवतु इत्यत्र विचारः नास्ति। असह विवक्षायामपि तंत्रं भवति। यथा श्वेतो धावति इत्यत्र श्व इतः धावति, श्वेतः अश्वः धावति, एवं रूपेण श्वेतो धावति इति वचनेन अर्थद्वयस्य लाभः भवति। अत्र एकशेषस्यापि स्थितिर्नास्ति इति कृत्वा एकशेष विषये एव तंत्रं भवति इत्यपि नास्ति। यत्र कुत्रापि एकेनैव पदेन अर्थद्वयस्य लाभः तत्र तंत्रेण अर्थद्वयस्य लाभः कर्तुं शक्यते। सकृतचरितत्वे सति बहुर्थबोधकत्वं तन्त्रत्वं तन्त्रस्य लक्षणस्य सत्त्वं। किन्तु भाष्यकारः तंत्र निर्देशाद्वा इत्येव कथं न स्वीकृतवान्। कात्यायनोऽपि अथवा एक शेष निर्देशोऽयं हल च इति हलन्त्यं संज्ञं भवति इति कथम् अत्र ब्रवीति भाष्यकारः ब्रवीति तथैव कात्यायनो ब्रवीति। अनेन ज्ञायते यत् क्वचित् असह विवक्षायामपि एकशेषः भवितुमर्हति इति प्रतीयते भाष्यकारबलेन। फलतः अत्र तंत्रेण चारणमपि करणीयम्। एकशेष निर्देशेनापि तत्र निर्देशेनापि कार्यं भवितुमर्हति। अत्र सौत्रत्वात् असह विवक्षामपि अत्र द्वन्द्वं स्वीकृत्य अत्र एकशेषः क्रियते। अनन्तरम् एकशेषः हलिति पदम् अवशिष्यते। हलान्त्यं हलन्त्यम् एक तत्र सकृतुच्चत्वसति बहुर्थबोधकत्वम् इति रीत्या वा यः शेति सालुक्म्यानार्थः विधा इति रीत्या वा हलिति पदेन हलित सूत्रस्य
हलति प्रत्याहारस्य उभयो ग्रहणं प्रथमेन हलपदेन हल इति सूत्रस्य ग्रहणं तेन हलि सूत्रस्य अन्त्यम् इति भवति हलन्त्यं च अन्त्यं हल च इति भवति रूपेण अर्थः निष्पद्यते इत्येव तत्र तथा वक्तुं शक्यते। किन्तु अत्र एक शेषे सति अत्र हलोः अन्त्यं हलन्त्यम् इति रूपं स्यात् तथापि अत्र विचारः कथं भवितुम् अर्हेत् यतो हलन्त्यम् इति सूत्रस्य तथापि अर्थबोधस्य अनापत्तिरेव स्यात् व्याख्याने भवितुम् अर्हति किन्तु एकस्य हलपदस्य अज्ञानात् सम्पूर्णसूत्रस्य अर्थबोधापत्तिः स्यादेव इति कृत्वा अत्र एकशेषपदम् अत्र आवृत्तिपरमेव इति रूपेण भवितुं शक्यते। फलतः अत्र सूत्रस्य आवृत्तिः क्रियते तत्र एकं हलन्त्यम् इति सूत्रं हलि सूत्रे अन्त्यं स्यात् इत्यर्थकं भवति अपरं च अन्त्यम् उदेशे अन्त्यं हल् इति स्यात् इत्यर्थकं भवति। एवं रूपेण अपि तथा व्याख्यानं यदा स्वीक्रियते तदा भट्टोजीदीक्षित कथनमपि उचितं भवितुम् अर्हति इत्येवम् एतस्य जनस्य आशयः। अग्रे तत्र भाष्यग्रन्थः वर्तते अथवा ऋकारस्यैव इदं गुणभूतस्य ग्रहणं तत्र उपदेशे जन्नासिक इति संज्ञा भविष्यति। एतद् भाष्यम् एकदेशी भाष्यं वर्तते। यतो हि तत्र कथम् एकदेशीत्वम् एतस्य अग्रे कथयामः। अथवा ऋकारस्यैव इदं गुणभूतस्य ग्रहणं यदा तत्र लिकारस्थाने गुणः भवति तदा लकारः अवतिष्ठते अत्र तस्य लकारस्यैव अत्र ग्रहणं भवति। तस्य संज्ञा कथं स्यात् उपदेशजनाति सूत्रेण तस्य संज्ञा भविष्यति। किन्तु अत्र लिकारस्य एकदेशः लपरत्वम् इति क्रियते तदापि अत्र अन्योन्याश्रय दोषः स्यात्। लकारस्य सत्याम् इति संज्ञायां हल् इति प्रत्याहारः हल् प्रत्याहारे जाते एव तत्र हलन्त्यं सूत्रस्य वाक्यार्थबोधस्य अच् प्रत्याहारस्य सिद्धिः भवति। यदा अच् प्रत्याहारस्य सिद्धिः तदा उपदेशे जन्नासिक इति सूत्रस्य अर्थबोधः तदा इति संज्ञा। तात्पर्यम् एवं वर्तते हलन्त्यम् इति सूत्रात् इति संज्ञा ज्ञानात् पूर्वम् उपदेशे जन्नासिक इति सूत्रस्यापि अर्थबोधः नास्ति। अतः अत्र दोषः अस्त्येव अन्योन्याश्रयरूपः अतः तथा न वक्तुं शक्यते। चेदुच्यते लृदित् इति वर्तते वाक्यं लृदित् इति ज्ञापनात् लिकारस्य इति संज्ञा भविष्यति अतः तस्य इतरेतराश्रयता अत्र न भवितुमर्हति चेदुच्यते तदपि नास्ति। अतः लृदित् इति वाक्यात् लिकारस्य संज्ञा भविष्यति इति न इतरेतराश्रम इति भगवतः भाष्यकारस्य अभिप्रायः इति चेत् कश्चन वक्ति तदा उच्यते अच् पद घटित सूत्रस्य कार्यभूत इत संज्ञा। अत्रापि अच् पदस्य व्यवहारः तवेद स्यात् अच् इति प्रत्याहारः सिद्धिः स्यात् तो लृतः इति बलादपि तथा कर्तुं न शक्यते इति धिया अत्र एतस्य समाधानं वदति। अथवा आचार्य प्रवृत्तिर्ज्ञापयति भवति लकारस्य इति संज्ञा यदयम् अडलं लितं करोति। अडल इत्यत्र यत्र अडल इत्यत्र लकारस्य संज्ञा भवति। अडल इति यः लकारः अनुबन्धः क्रियते तत्र अनुबन्धकारण सामर्थ्यात् लकारस्य संज्ञा भवति इति स्वीक्रियते। फलतः अत्र लकारस्य संज्ञा स्यात्। यदा लकारस्य संज्ञा स्यात् तदा हलित् प्रत्याहारस्य बोधः स्यात् हलन्त्यं सूत्रस्य अर्थबोधः स्यात् तदा संज्ञा ज्ञानं स्यात् समेषां तदा अच् प्रत्याहारस्य ज्ञानं स्यात् तदा उपदेशजन्नासिक सूत्रस्यापि अर्थबोधः स्यात् इत्याशयः। तो अनया रीत्या वणलः लकारः स्वरार्थः कृतः। स्वरार्थः तत्र वर्तते असत्याम् इति संज्ञायाम् अत्र लित् स्वरस्य कथनमेव न भवितुमर्हति।
चेदुच्यते अत्र श्रवणार्थः लकारः तदपि न श्रवणार्थस्तु णलः न लकारः कथं हलङ्ग्याभ्यो दीर्घासुते स्पृक्तं हल इति सूत्रे हल ग्रहणात् अत्र णल व्याप्त्यर्थत्वात् फलतः अत्र किं स्यात् बिभेत् इति णल व्याप्त्यर्थम अत्र हल ग्रहणं कृतं वर्तते लकारस्य श्रवणे अपृक्तत्वाभावात् लोपस्य अप्राप्तिः किं हल ग्रहण इत्यत्र लकारः अपृक्तः यदा नास्ति यदा पृक्तः नास्ति तदा तस्य लोपस्य प्राप्तिरेण से अतः हल ग्रहणस्य किमर्थं सूत्रे हलङ्ग्याभ् सूत्रे यत् हल ग्रहणं वर्तते तेन हल ग्रहणस्य सामर्थ्यम् अन्यथा हर इत्येव सूत्रं स्यात् अत्र कुत्रापि हकारः तथा न गृह्यते इति रूपेण कश्चन तत्र परिहारः अत्र कृतः वर्तते अतः लृदित् इति ज्ञापकत्वमपि अत्र सफलं नास्ति सर्वेषाम् अचाम् इति संज्ञाकाले तस्यापि त्वलाभात् अतः एवं ळलः लित्वस्यापि ज्ञापकता अत्र ज्ञापकतोक्तिः या वर्तते सा इति संज्ञा प्रवृत्ति काले णलः लस्यापि तत्प्रवृत्त्या ज्ञापकात् संभवात् अतः तथा ज्ञापकत्वं न वर्तते फलतः एक शेष निर्देशात्वा इत्येव समाधान उच्यते एवं रूपेण एतद् व्याख्यानं संपन्नम् इतरेषाश्रय दोषरूपम् अत्र भाष्यानुसारेण अत्र अन्योन्याश्रय दोष परिहाराय केवलम् एक शेष निर्देशाद्वा इत्येव स्वरूपं वर्तते एक शेष और अन्यत् किमपि स्वरूपं नास्ति सूत्रावृत्ति रूपं यत् स्वरूपं वर्तते भट्टोजी दीक्षितेन विहितं तत्सर्वम् एक शेष निर्देशाद्वा सिद्धम् इत्यस्यैव तात्पर्यमादाय तथा विहितं वर्तते इत्येवं वक्तुं शक्यते अत्र अपरः विचारः आयाति यदा उपदेशे स्थितानाम् अन्त्यानां हलाम् इति संज्ञा भवति तदा यत्र प्रातिपदिकानां निर्देशः तत्रापि संज्ञायाः प्रसक्तिः स्यात् तदर्थं कश्चन यत्नः करणीयः तस्मिन् विषये वार्तिककारः कथयति प्रातिपदिक प्रतिषेधो अकृत्तद्धिते अकृत्तद्धितान्तस्य प्रातिपदिकस्य प्रतिषेधो वक्तव्यः तत्रोच्यते कृदन्तस्य तद्धितान्तस्य प्रातिपदिकस्य तत्र निषेधः कथं नास्ति कथं तत्र निषेधविषये नोच्यते तद् भिन्ने प्रातिपदिके निषेधविषये उच्यते एतस्य कारणं किमस्ति एतस्य समाधानं विददाति स्वयं तत्र भाष्यकारः एव कुम्भकारः नगरकारः औपगवः कापटवः अत्र एवं भवति तत्र अपवाद विषय परिहारेण इत संज्ञायाः प्रवर्तनात् पूर्वं प्रातिपदिक संज्ञा भवति अर्थात यदा कुंभं करोति इति विग्रहे कुंभ अस्क्रि अण् इत्यवस्थायामेव अत्र कृत्तद्धि समासः सूत्रेण प्रातिपदिक संज्ञा भवति तथैव उपगोरपत्यम् औपगवः इत्यत्रापि उपगु गश अण् इत्यवस्थायामेव तत्र कृत्तद्धितत्वात् प्रातिपदिक संज्ञायाः प्राप्तिर्भवति चेत् अकृत्तद्धित इति नोच्येत तर्हि अत्र अणघटकस्य णकारस्य उभयत्र इति संज्ञा न भवितुमर्हेत् इति कृत्वा अत्र अकृत्तद्धित इति ग्रहणम् अत्र कृतं वर्तते प्रातिपदिकस्य इति संज्ञायाः निषेधस्य सत्वात् उदश्वित् सकृत् इति शब्दद्वयम् अत्र उदाहरणत्वेन प्रदर्श्यते
अत्र तकारस्य इति संज्ञास्य प्रश्नः भवति तकारस्य इति संज्ञायां जातायाम् एतस्य इति संज्ञायाः किं प्रयोजनं सिद्ध्येत इति प्रश्नः अत्र आयाति। अत्र उदाश्रित शकृत इति पदं तत्र सामान्येन अत्र सकृत इति पदम् उदाश्रित इति पदम् अव्युत्पन्नं प्रातिपदिकम् अथवा सामान्येन चेत् एतेषां तत्र उत् तत्र एवमपि एतस्मिन् विषये वक्तुं शक्यते यत् अत्र उदाश्रित इति यद् वर्तते शकृत इति वर्तते औणादिकत्वेन प्रत्ययेन कदाचित् एतेषां सिद्धिः अपि भवितुमर्हति। उदकं शुद्ध्यते इति उदाश्रित श्रूयते इति उच्यते तर्हि अत्र उदकं श्रूयते इति उदाश्रित अत्र क्युप् प्रत्ययः ह्रस्वस्फृत् तुक् इति तुगागमः एवं रीत्या अत्र एतस्य स्वरूपं सिद्ध्यति उदाश्रित इत्यस्य उदकेन श्वयते इति उदाश्रित। एवं अत्र सकृत इति पदस्यापि विषये तथा कर्तुं शक्यते। शक धातुः ऋतिन् प्रत्यये कृते सति अत्र शकृत इति उत्पद्यते भवति एवं रूपेण कदाचित् एतेषां विचारः कृतः वर्तते। अत्र चेत् एतेषाम् उदाश्रित घटकस्य तकारस्य सकृत घटकस्य तकारस्य इति संज्ञा स्यात् तर्हि किं भवेत् इति प्रश्नः। एतस्य समाधानं विदधाति भाष्यकारः इदर्थाभावात् सिद्धम् इत कार्याभावात् अत्र इत संज्ञा न भविष्यति। अत्र इत कार्य इत अर्थात प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते इति नियमस्य सत्त्वात् अत्र उदाश्रितकारसिद्धकरणस्य सकृत्तकारसिद्धकरणस्य किमपि प्रयोजनं नास्ति चेदुच्यते अत्र एतस्य प्रयोजनं वर्तते। भाष्यकारः व्याख्याति इदमस्ति इत कार्यं तित्स्वरितम् इति स्वरितत्वं यथा स्यात्। अत्र यदा उदाश्रितकारस्य संज्ञा स्यात् सकृत्तकारस्य संज्ञा स्यात् तदा तित्स्वरितम् इति सूत्रेण अत्र स्वरितत्वं स्यात्। एवं अत्र स्वरितविधानम् एतस्य फलमस्ति। भाष्यकारः कथयति नैतदस्ति प्रत्ययग्रहणं तत्र चोदिष्यते अर्थात तत्र यः प्रत्ययः तत्र संजातः तद् घटकस्य तकारस्य यदा संज्ञा भवति तदैव तत्स्वरितं येन स्वरितस्य स्वरूपम् आयाति। अत्र तु प्रत्ययघटकत्वं नास्ति अतः अत्र स्वरः न भवितुमर्हति। एतस्य समाधानं व्याख्यानं कैयटः कथयति उदाश्रित सकृत इति चैतौ अवितुपन्नौ। उदाश्रित शब्दः सकृत शब्दः अवितुपन्न शब्दः घटकः तकारः तत्र प्रातिपदिक घटकः तकारः न तु प्रत्यय घटकः तकारः तस्य संज्ञायां जातायामपि तित्स्वरितम् इत्यनेन प्राप्तस्य स्वरस्य सिद्धिः न भवितुमर्हति। सकृत इति शके ऋतिन् इति यद्यपि व्युत्पाद्यते तथापि उपदेशे तकारो अन्त्यः न भवति। उपदेशे तकारः अन्त्यः नास्ति अतः इति संज्ञा न प्रवर्तते। अत्र उपदेशः तकारः अन्त्यः न भवति इति संज्ञा न प्रवर्तते। एतस्मिन् विषये किंचित् चिन्तनं वर्तते नागेशभट्टस्य। एवं उदाश्रित विषये कद उदिकेन श्वयते इति व्युत्पत्तौ अपि
अस्य तकारस्य तुका निष्पन्नत्वात् प्रत्यवयवत्वाभावात् तत्रापि यद्व्युत्पन्न कथनं चिन्त्यं फलम्। अत्र उभयत्र चिन्तनम् उदकेन श्वयते, उदकेन श्वयते इति उदश्वित्। अत्र ह्रस्वस्य पिति कृत् तुक् इत्यनेन तुगागमः भवति। तुगागमः अत्र तुक् भवति प्रकृतेः तुगागमः, न तु प्रत्ययस्य प्रत्ययम् उद्दिश्य तुगागमः। फलतः प्रकृत्यवयवो भवति तकारः, तस्य इत्संज्ञायाः प्रवृत्ति स्वयमेव न स्यात् व्युत्पन्नावस्थायामपि। अतः उदश्वित् इति विषये अत्र तत्र अव्युत्पन्न कथनमपि चिन्तनीयं वर्तते इति एतेषाम् आशयः। अपि च तत्र उपदेशे तकारः अन्ते इति विषयेपि इदमपि उक्तरीत्या चिन्त्यं। भासस्वरसस्तु अव्युत्पन्नत्वे एव इति बोधः। किंच उपदेशे इत्यनुवृत्तौ प्रातिपदिक प्रतिषेध इति वार्तिकानुत्थानमेव उद्देशस्य प्रातिपदिकानां नोपदेशः इति आदिति सूत्र भाष्योक्ते। अत्र नागेशस्य कथनम् उचितं न प्रतीयते। कथं नागेशः स्वयमेव स्वीकरोति। तत्र उपदेशजन्नासिक इति सूत्र व्याख्यान प्रसंगे यतो हि भाष्यकारोऽपि तथा स्वीकृतवान् यत् उद्देशोपदेशयोः संकीर्णत्वम् उपपाद्य तत्र प्रातिपदिकानामपि तत्र ग्रहणं भवति, तेषां तथा ग्रहणं भवेन्नाम एतदर्थम् उपदेशयोः उभयोरपि ग्रहणं तत्र विहितं वर्तते। अतएव तत्र उपदेशने जनुनासिक इति सूत्रस्य रूपं वार्तिककारः कथितवान्। अनन्तरं तत्र भाष्यकारेण अत्र कृत्यल्युटो बहुलेति बाहुलकात् अत्र करणे घ इति मत्वा तस्यापि समाधानं तत्र कृतं वर्तते। फलतः अत्र उद्देशस्य प्रातिपदिकानोदेशे इति रीत्या अत्र कथनं तथा नोचितम्। एवं वक्तुं शक्यते यत् प्रत्यक्षमाख्यानम् उपदेश इति विषये यत् उक्तं वर्तते, यतो हि उपदेश शब्दः करणघयन्तः इति मतं वर्तते नागेशभट्टस्य, अपि च प्रदीपकारस्य भट्टोजीदीक्षितस्य च मतं वर्तते यत् हलन्तमित्यत्र उपदेशे जन्नासिक इत्यत्र यः उपदेश शब्दः सः भावघयन्तः भावघयन्तम् उपदेशपदं मत्वैव अत्र कथनं वर्तते। शके रीतिन यद्यपि व्युत्पाद्ये तथापि उपदेशे तकारस्य अन्त्यः न भवति। उपदेशः रीतिन इति तकारः तन्मध्यगतः वर्तते। फलतः तत्र उपदेशत्वं नास्ति इति कृत्वा तकारस्य संज्ञानं भवितुमर्हति। एवम् उक्तम्। अतः अत्र कैयटमतेऽपि दोषः नास्ति इति वक्तुं शक्यते। अग्रे तत्र विचारः प्रवर्तते इह तर्हि राजा तक्षन् इनित्यादि आद्युदात्तं यथा स्यात्। यथा राज्यदीप्तौ धातोः एवं तक्षधातुः अत्र वर्तते। एतेषां व्युत्पन्नत्वात् अत्र नकारस्य लोपस्य प्राप्तिर्भवति। इत्यादि आद्युदात्तं यथा स्यात्। अत्र राजदित्यत्र तक्ष इत्यनकारस्य संज्ञायां जातायां तत्र संज्ञात् तत्र इनित्यादि नित्यं सूत्रेण अत्र आद्युदात्तता स्यात्। अतः प्रातिपदिकस्य प्रतिषेधः करणीयः। यदा प्रतिषेधः क्रियते एतेषां नकारस्य संज्ञा न भवति, तदा न कश्चन दोषो भवति इति भाष्यकारः अत्र आक्षेपं दत्तवान्। एतस्य विचारं कैयटः प्रस्तौति
अव्युत्पन्न पक्षेपि अनयोः अवश्यम आद्युदात्तत्वनिष्ठेभ्यो तथा तत्र अव्युत्पन्न पक्षेपि आद्युदात्तता तत्र अपेक्षिता वर्तते तत्र आद्युदात्तस्य आद्युदात्तत्वे किं प्रयोजनं संज्ञा स्यात् इति वक्तुं शक्यते। यदा स्वयमेव आद्युदात्तः सः शब्दः वर्तते पुनः आद्युदात्तस्य विधानस्य का आवश्यकता इति प्रश्नः। तस्मिन् उच्यते आमन्त्रित निघात प्रतिषेधार्थम आद्युदात्तत्वं यत्र आमन्त्रितम् आमन्त्रितस्य च इति यत्र अष्टमिकम् आमन्त्रित सूत्रं वर्तते तेन सूत्रेण अत्र सर्वानुदात्तता न भवेत् तत्रापि आद्युदात्तता स्यात् इति तदर्थं वर्तते। नङि संविद्योरिति न लोपस्य प्रतिषेधो न इत संज्ञायाः इति तत्प्रतिबद्धः स्वरः स्यात्। एवं तत्र विचारः तादृशः समागतः। अग्रे भाष्यकार एतत् समाधानं विदधाति इनित्युच्यते तत्र व्यपवर्गाभावः न भविष्यति। अत्र व्यपवर्गाभावः न भविष्यति तत्र नित्यादिर नित्यम् इति नित्परः नास्ति इति भावः। व्यपवर्गाभावः इत्यत्र नित्परः अत्र अयं नास्ति। कदा नित्परः भवति यदा सौवर्यः सप्तम्यः तदन्त सप्तम्यः इति पक्षः तदापि निदेव अयं न तु निदन्तः इति नास्ति स्वरः। अर्थात् अयं सौवर्यः तत्र सौवर्यः सप्तम्यः तदन्त सप्तम्यश्च अत्र स्वर विषयणी यत्र स्वरस्य भावः सौवर्यं स्वर विषयणी या सप्तमी सा सप्तमी अश्च तदन्त सप्तमी स्वर विषयणी सप्तमी सौवर्या सप्तमी कथ्यते। तदेव लिखितं सौवर्या सप्तम्यः तदन्त सप्तम्यः इति पक्षः तदापि नित एव अयं स्यात् निदन्तः इति न स्यात् अतः स्वरः अत्र न प्रभूतमर्हति। अत्र तु पक्षे श्रोत्रियन इति यदा वाक्यार्थे पदवचनं तदा स्वरो न सिद्ध्यति। यदा तु छान्दसः श्रोत्रभावः घन प्रत्ययः तदा निदन्तत्वात् स्वरसिद्धिः श्रोत्रिय इति शब्दे भवति। यदा श्रोत्रियन इति शब्दः तदा तत्र निस्वरस्य स्थितिर्न भवति। एवं रूपेण तस्य तात्पर्यम्। अग्रे उच्यते इदं तर्हि स्वर उपोत्तमं हृत् इत्येश्वरः स्यात्। अत्र स्वर इति निपातः तस्य रेफस्य तत्र इत्ते कृते सति उपोत्तमं हृत् इति सूत्रेण स्वरस्य विधानं स्यात् तद् न भवेत् तादृशं तत्र एतस्य तत्र प्रयोजनं सिद्ध्यति इति विधानस्य तस्य प्रयोजनस्तत्र सत्ताति संज्ञा भविष्यति सा न भवेत्। अतः प्रातिपदिक प्रतिषेधो करणीयः इति पक्षः भवति। तदा उच्यते स्वरितकरण सामर्थ्यात् न भविष्यति अतः स्वरितत्वं तत्र वर्तते। अतः उपोत्तमरीति इत्यनेन स्वरः न स्यात्। न्यं स्वरौ स्वरितौ इति तत्र प्रतिपादितमस्ति। तथा स्वर शब्दः तत्र स्वरितः भवति। फलतः तस्य उपोत्तमम् इत्यनेन उपोत्तम तस्य अन्त्यस्य उत्तम विधानाय सूत्रं वर्तते तस्य प्रवृत्तिरत्नं भवति। भवतु नाम तत्र न स्यात् अन्तरित्य तु भवितुमर्हति। तदा किं करणीयम् उत्तम शब्दः त्रिप्रभृतिषु वर्तते। अर्थात् यत्र यस्मिन् शब्दे त्रयः अचः भवन्ति तस्मिन् विषये एव उपोत्तम हृत् इति शब्दः प्रवर्तते। न चात्र त्रिप्रभृतयः सन्ति अन्तरित्यत्रापि तत्र स्वरत्रयं नास्ति इति कृत्वा एतस्य प्रवृत्तिर्न भवति। चेदुच्यते भवतु नाम तत्र सनुतरिति शब्दः अत्र उपोत्तमं हृत् इत्येन स्वरः अत्र तु हि त्रिप्रभृतत्वं वर्तते एव। तर्हि कः दोषः उच्यते अन्तोदात्त निपातनं करिष्यते। अत्रापि निपातनात् अयं सनुतर शब्दः उदात्तान्तः वर्तते। अतः अन्तोदात्तत्वात् तत्रापि नित स्वरः बाधकः न भविष्यति।
अतएव अत्र यत् इत कार्याभावात् इत संज्ञा न स्यात् फलतः अत्र किं करणीयम् अत्र इत कार्यं भविष्यति तत्र इत संज्ञा यदा अत्र अगस्त्य कौंडिन्य अगस्त्य कुंडिनच् अस्त्र इत्यत्र अगस्त्य शब्दात् कुंडिन शब्दात् अत्र कुंडिनच् कुंडिन शब्दात् अत्र अगस्त शब्दात् अत्र कौंडिन्यः अगस्त्य इति अत्र ण्यत् प्रत्ययः भवति तदर्थं तत्रापि अयं दोषः स्यात् एतदर्थम् अत्र प्रातिपदिकात् प्रतिषेधो प्रत्यध्यते इत्येव रूपेण एतस्य व्याख्यानं विहितं वर्तते। अनेन स्पष्टं भवति यत् भाष्यकारेण सूत्रस्य आवृत्ति विषये किमपि तथा चिन्तनं नास्ति किन्तु एकशेष निर्देशात् वा इति यत् कथनं भाष्यकारस्य वर्तते तस्यैव फलितार्थम् आदाय एतस्य सूत्रस्य तत्र प्राप्तस्य अन्योन्याश्रय दोषस्य परिहारार्थम् आवृत्तिरूपः विकल्पः कश्चित् चितः भट्टोजी दीक्षितेन किन्तु भाष्यकारदृष्ट्या अन्यदृष्ट्या हलन्तिं तत्र हल इति विषये केवलं तन्त्रेणैव विचारः भवति तथैव अन्ये ये ग्रन्थकाराः सन्ति व्याख्यातारः ते तथैव अनुसृतवन्तः इति अत्र ध्येयम् इत्येवमेव अत्र अद्य भवति यतो हि अन्यसूत्रस्य व्याख्यानस्य समयः नास्ति इति कृत्वा अत्र विरम्यते। जयतु संस्कृतं जयतु भारतम्।